नमो भगवते वासुदेवाय नमः। ॐ विश्वं विष्णु वषट्कारो भूतभव्यभवत् प्रभु। भूतकृतभूतभृतभावो भूतात्मा भूतभावन। भूतात्मा परमात्मा च मुक्तानां परमं गति। अव्ययः पुरुषसाक्षी क्षेत्रज्ञो अक्षर एव च। योगो योगविदान्नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः शर्वः शिवः स्थाणु भूतादिनिधि अव्ययः। सम्भवो भावनो भर्ता प्रभवः प्रभु ईश्वरः। स्वयंभू शम्भु आदित्यः पुष्कराक्षो महास्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः। विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः। अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतरदनः। प्रभूतः त्रिककुबधाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृति आत्मवान्। सुरेशः शरणं शर्म विश्वरेता प्रजाभवः। अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादि अच्युतः। वृषाकपियमेयात्मा सर्वयोगविनिःसृतः। वसुमनाः सत्यसमात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुविश्वयोनिः शुचिश्रवाः। अमृतः शाश्वतः स्थाणु वरारोहो महातपाः। सर्वगः सर्वविद्भानु विश्वकसेनो जनार्दनः। वेदो वेदविद अव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूह चतुर्दष्ट्र चतुर्भुजः। भ्राजिष्णुभोजनं भोक्ता सहिष्णु जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशु अमोघः शुचियुर्जितः। अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्य सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धि महावीर्यो महाशक्ति महाद्युतिः। अनिर्देश्य वपुः श्रीमान् अमेयात्मा महात्रिभृक्। महेश्वासो महीभर्ता श्रीनिवास सताङ्गतिः। अनिरुद्ध सुरानन्दो गोविन्दो गोविदाम्पतिः। मरीचिदमनोहसः सुपर्णो भुजगोत्तमः। हिरण्यराधः सुतता पद्मनाभः प्रजापतिः। तं मृत्यु सर्वद्रो सिंहसमधाता सन्धिवानस्तरः। अजाौदरमर्शन शास्ता विश्रुतात्मा सरारिः। गुरुः गुरुतमो धामः सत्यः सत्यपराक्रमः। निमिषो अनिमिषः स्रत्वी वाचस्पतियोदारकैः। ब्राह्मणे श्रीमान् न्यायो नेता समीरण। सहस्रनमं स्तोत्रम् exactly as a tridilana.
संस्कृतपथा शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं रहस्रं वर्धको वहनि अनिलो धरणीधर सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सकृतः साधु नारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्टः शिष्टकृत्शुचित् सिद्धार्थ सिद्धसंकल्प सिद्धिद सिद्धिसाधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहदरूप शिपिविष्ट प्रकाशनः ओजतेजोद्युतिधर प्रकाश आत्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्र चन्द्रांशु भास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो अनलः कामः कामकृतकान्तः कामः कामप्रदः प्रभुः युगादिकृत युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टो विशिष्ट शिष्टेष्ट शिखण्डी नहुषो वृष क्रोधः क्रोधकृतकर्ता विश्वबाहु महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपामनिधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु अधिदेह पुरन्दरः तारर्शूरः शौरिजनेश्वर अनुकूलः शतावर्त पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भ शरीरभृत महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतु दामोदरः सः महीधरो महाभागो वेगवान् अमिताशनः उद्भवः शोभनो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः पररद्दि परमस्पष्ट तुष्ट पुष्ट शुभेक्षणः रामो विरजो मार्गो नेयो नयो अनयः वीरः शक्तिमतां श्रेष्ठ धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कानः परनेष्ट्री परग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरः स्थानः प्रमरं द्यजमव्ययम् वरथो अनरथो महोकोसु महागो गोमहादनः अनर्गन्धस्तविष्टुवधूर्धर्मयूपो महोमथ वक्षुप्रणीनिनः शक्ते क्षम क्षाम सङीहनः यज्ञभिक्षुमहे चष्ट कुतु सक्रन् सकर्गते सर्वदक्षी विमुक्तापं सर्वज्ञो व्यालमुत्तमन् शवृतः सुमथः सूक्ष्म सुघोष सुथद सुहृतः मनोहरो जिक्क्रोधो वीरमाहुर्विदररः स्वापर स्वदशो व्यातेनेकात्मानेतु तरमकृत वत्सरो वत्सरो वत्सरत्नगरखूधनेश्वरः उत्तरो गोपतिर्गोप्ता जानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो अमृतपः सोमः पुरुजितपुरुषोत्तमः विनयो जय सत्यसन्धो दाशारः सात्वतां पतिः
जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हस्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गम्भीरो गहनो गुप्तश्चक्रगदाधरः वेधास्वाङ्गोजितः कृष्णो द्रुरुसङ्कर्षणो अच्युतः वरुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णु गतिसत्तमः सुधन्वा खण्डपरशुरदारुणो द्रविणप्रदः दिवि स्पृक् सर्वदृक्व्यासो वाचस्पति अयोनिजः त्रिसामासामगः सामनिर्वाणं भेषजं भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणः शुभाङ्गशान्तितः सृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्तिनि निरुक्तात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतांवरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः सक्षः सङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतः चक्षुरनीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धों प्रतिरथः प्रद्युम्नोमितविक्रमः कालनेमिनिहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशरः केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देशः पुरविष्णुः वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद् ब्रह्मणो ब्रह्मे ब्रह्मव्यो ब्रह्मिरप्रियः महाप्रमो महाकर्मा महातेजो महोरगः महाप्रतुरमहायज्वा महायज्ञो महाहगः स्तयस्तदप्रियः स्तोत्रं स्कतिस्तोतारलपियः पुनः पूरयिता पुण्यः पुण्यतीर्किरणामयः मनोजवस्तीर्घकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुरवसुमराहवे सत्कतिः सकतिः सत्ता सत्तोतिः सत्परायणः सुरसेनो यदुश्रीष्कः सिन्निवासः सुयामुरः भूता वासो वासुदेवः सर्वासुमिनयो वनरः दर्तः दर्पदो दृप्तो दर्भरो वधा पराजितः धर्मगुभरमकृत् धर्मी सदसक्षरम् अक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृत्तगुरुः विश्वमूर्ति महामूर्ति दीप्तमूर्ति अमूर्तिमान अनेकमूर्तिर्व्यक्तः शतमूर्ति शताननः एकोनैकः सवक्कः किं यत् तत् पद्मनुत्तमं लोकबन्धु लोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णो हेमाङ्गो वराङ्गचन्दनाङ्गदी वीरः विषमशून्यो धृताशिरार्चलश्चलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधमेधजो धन्यः सत्यमेधाधराधरः तेजो विशोद्युतिधर सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूः चतुर्गति चतुर्रा
चतुरात्मा चतुर्भाव चतुर्वेदविदेकपाद समावर्तो अनिवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दोरत्ननाभ सुलोचन अर्को वाजसन शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वर महाहृदो महागर्तो महाभूतो महानिधः कुमुदः कुन्दरः कुन्दः परजन्यः पावनोऽनिलः अमृतांशो अमृतः सर्वज्ञः सर्वतोमुखः सुलभः सुररतसिद्धः शत्रुजिच्छत्रुतापनः न्यक्रोधो औदुम्बरो अश्वत्थचाणुरान्ध्रनिषुदनः सहस्रार्चि सप्तजिहः सप्तेधा सप्तवाहनः अमूर्तिरनघो अचिन्त्यो भयकृत् भयनाशनः अनुबृहत् कृशस्थूलो गुणभृन्निर्गुणो महा अकृतः स्वकृतः स्वास्य प्राग्वंशो वंशवर्धनः भारवृत् कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दण्डोयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्यवान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्हो अर्हः प्रियकृत प्रीतिवर्धन विहाय सगतिर्ज्योति सुरुचिर्हुत भुग विभू रविरविरोचन सूर्य सविता रविलोचनः अनन्तो हुत भुक्भोक्ता सुखदो नैकजोग्रज अनिर्वीण सदामर्षि लोकधिष्ठानमभूत सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृतः स्वस्ति स्वस्ति भुक्तु स्वस्ति दक्षिणः हरोप्यकुम्भरिजप्रीविक्रन्यो रिजितशासमुः शब्दादिदः सप्यसः शिशिरः शरभरेतरः अग्रोरदर्शनो दक्षो दक्षिणः शमिनो वरः उग्वत्तमो वीतभिळ पुण्यश्रवणभीर्करः मुक्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः धीरहारुज्जन सन्तो जीवन वनवस्तिकः अनन्तरूपो अनन्तश्री जितमन्युभयापहः चतुरश्रो गम्भीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृतः प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञाङ्गो यज्ञवाहनः यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानसामगायनः देवकीनन्दनः सृष्टाक्षितीशः पापनाशनः शङ्खबृन्नन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति वनमाली गदी शारङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुवासुदेवो अभिरक्षतु।